वर्तमान्यः मङ्गलाचरणं करिष्यामः। ॐ यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणोः सेव्यतामक्षयो धीराः स श्रिये चामृताय च। नमः पाणिनिकाध्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो महर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य प्रथमस्य स्वर्गवर्गस्य अध्ययनं कुर्वन्तः स्मः। अस्माकं क्रमे द्विपञ्चाशः पाठः गतपाठः प्रवृत्तः, यत्र अग्नेः चतुस्त्रिंशतः नाम्नाम् अध्ययनम् आरब्धमस्ति। तत्र कानिचन नामानि त्रिपञ्चाशेन पद्येन पठितानि। अग्निर्वैश्वानरो वह्निः, वीतिहोत्रो धनञ्जयः, कृपीडयो निर्ज्वलनो, जातवेदास्तनूनपात् इति। इदानीं तावत् अस्माकं क्रमे त्रिपञ्चाशः पाठः अमरकोशस्य आरब्धः भवति। तत्र चतुष्पञ्चाशं पद्यम् अग्रे पठामः। पद्यमित्थं भवति: बर्हिः शुष्मा कृष्णवर्त्म, शोचिष्केश उषर्बुधः, आश्रयाशो बृहद्भानुः, कृशानुः पावको नलः इति। बर्हिः इत्यादीनि कानिचन नामानि अद्य वयं पठामः। तत्र बृंहति इति बर्हिः इत्यस्य व्युत्पत्तिः उच्यते। ब्रीहि वृद्धौ, वृद्ध्यर्थकः ब्रीहि धातुः इदित् भवति। इदितोऽनुम् धातोः अनेन सूत्रेण नुमागमः भवति। बृन्ह, बृन्ह, बृन्ह इति जायते। ततः उणादिसूत्रमस्ति बृंहेर्नलोपश्च। अनेन कार्यद्वयं भवति। इस् इति प्रत्ययः भवति, किञ्च नकारस्य लोपः अपि भवति। नुमागमेन लब्धः यः नकारः, तस्य लोपः अपि भवति। अतः बृ ह इ, इसः इ अवशिष्यते, सकारस्य इत् संज्ञा भवति हलन्त्यमित्यनेन। तर्हि बृ ह इ इति स्थिते पुगन्तलघुपदस्य च इत्यनेन उरण्डपरः इत्यनेन च ऋकारस्य स्थाने अर् इति गुणः भवति। बर्ह् इ, बर्हि। ततः तत्र सस्य नाम विभक्तिकार्ये कृते सुप्रत्ययः आगच्छति। बर्हिः इति साध्यते। इकारान्त पुल्लिङ्गवत् अस्य शब्दाः भवन्ति। पुल्लिङ्गोऽयम् इत्युक्तम्। बर्हिरुक्तो बृहद्भानुः इत्यमरमाला पुंस्काण्डे पाठात्। नाम कस्मिंश्चित् ग्रन्थे एवम् अस्य लिङ्गविषये अपि उक्तम् अस्ति। बर्हिः उक्तः, उक्तः नाम उक्तः इति विशेषणपदं दृष्ट्वापि पुल्लिङ्गे एषः शब्दः इति अस्ति। हम्म।
अग्रे अग्रिमं नाम अस्ति तत्र एकनिमिषम्। सुष्मा। सुष्मा इति तद्विषये कथयति। शुष्यति अनेन। पूर्वं तु बृहति। बृंहति इत्यत्र किमुक्तं? बृंहति नाम वृद्धौ वृद्धिं प्राप्नोति यः सः। शुष्यति अनेन नाम येन शुष्यति शुष्कं भवति यत्किमपि। येन भवति सः एषः शुष्मा भवति। शुष शोषणे इति धातोः अन्येभ्यो उपदृश्यन्ते इति सूत्रेण मनिन् प्रत्ययः भवति। मनिनः मन् अवशिष्यते। नकारस्य इति संज्ञा इकारः उच्चारणार्थः। शुष् मन् पुगन्तलघुपदस्य चित्रेण गुणः भवति। नैव। गुणः प्राप्तः भवति परन्तु संज्ञापूर्वकः विधिरनित्यः इति काचित् परिभाषा। तया परिभाषया अत्र गुणः न भवति। संज्ञापूर्वकत्वान् न गुणः। अतः शु इत्यत्र विद्यमानः उकारः यथावत् तिष्ठति। शुष्मन् शुष्मन् इति शब्दः जायते। ततः राजन् इत्यस्य रूपाणि यथा भवन्ति राजा राजानौ राजानः तद्वत् शुष्मा शुष्माणौ शुष्माणः इमानि रूपाणि भवन्ति। शुष्यति जलं जलम् अपि शोषयति शुष्यति अनेन अतः शुष्मा एषः अग्निः भवति। क्वचिदेषः अकारान्तः अपि अस्ति। तद्विषये अपि व्युत्पत्तिः उक्ता अस्ति। शुषेः अन्तर्भाविन्यर्थात् असि सि वि सि शुषिभ्यः कित् इति मनि प्रत्यये एवम् अकारान्ततया अपि सिद्धिः प्रदर्शिता परन्तु अमरकोशे तावत् सुष्मा इति नकारान्ततया पाठः कृतः अस्ति। अग्रिमः शब्दः भवति कृष्णवर्त्मा इति। कृष्णवर्त्मा इत्यस्य कृते किं कथयति? कृष्णः धूमः वर्त्मा अस्य अतः कारणात् एषः कृष्णवर्त्मा भवति। सम्यक्। वर्त्मन् शब्दः भवति मार्गार्थे। वर्त्मा वर्त्मानो वर्त्मानः पन्थाः इति अर्थे। नाम यस्य मार्गः कृष्णः अस्ति। कृष्णशब्दः अत्र धूमार्थे प्रयुक्तः अस्ति। धूमः से मार्गः भवति। नाम अग्निः अत्र अस्ति इति यदि अग्निं प्रति गन्तव्यं तर्हि तत् अग्निं प्रति गन्तुं धूमः मार्गः अस्ति। धूमं दृष्ट्वा अग्निं प्रति गन्तुं शक्यते। अत एव यत्र यत्र धूमः तत्र तत्र वह्निः इति वदन्ति खलु। एवमस्ति। तर्हि अत्र कृष्ण उपपदे क्षन्तव्यं बहुव्रीहिः अस्ति। कृष्णवर्त्मन् नकारान्तः शब्दः यथा राजन् शब्दस्य रूपाणि भवन्ति तद्वत् अस्यापि रूपाणि भवन्ति। कृष्णवर्त्मा विधुन्तुदे राहु अर्थे अपि भवति। दुराचारे हुताशे च दुराचारार्थे अपि भवति। हुताशः हुताशः नाम तदेव अग्निः अग्न्यर्थे अपि भवति इति प्रक्षिप्तश्लोकेन उच्यते। सम्यक्। अग्रिमशब्दः अस्ति शोचिष्केशः। शोचींषि शोचिः शोचिषि शोचींषि
नपुंसकलिङ्गे अस्ति। शोचिष शकारान्तशब्दः भवति। ज्वालाः, शोचिशब्दः अत्र ज्वालार्थे प्रयुक्तः वर्तते, अग्निशिखाः भवन्ति। केशाः इव अस्य। ज्वालाः अस्य अग्निदेवस्य केशाः इव भवन्ति, अतः एषः शोचिष् केशः भवति। नित्यं समासेन उत्तरपदस्थस्य इति षत्वम्। वस्तुतः शोचिस् इति शब्दः भवति, तस्य सकारस्य ऋत्वं विसर्गः भवति, तस्य विसर्गस्य षत्वं नित्यं समासेन उत्तरपदस्थस्य इत्यनेन भवति, अतः शोचिष् केश इति जायते। ततः विभक्तिकार्ये कृते शोचिष्केशः इति सिद्ध्यति। शुच धातु इसी प्रत्ययं कृत्वा शोचिष शब्दः सिद्धः भवति, अग्रे पठिष्यते। अ, के अर्थात मस्तके, क शब्दः मस्तकार्थे भवति। के शेते, नाम मस्तकस्य उपरि शयनं करोति यः स, अथवा तिष्ठति इति अर्थः तत्र। करोति यः सः केशः भवति इति केशपर्यायेषु अग्रे पठ्येत। आम्। शोचिष्केशः उषर्बुधः, एवमस्ति खलु अग्रिमः शब्दः, उषर्बुधः इति। एतं पश्यामः। उषः प्रभाते सन्ध्यायाम् इति विश्वः, नाम उषः शब्दः प्रभातकाले अस्ति, सन्ध्यार्थे अपि अस्ति। सन्धिकालः यः भवति खलु, न दिनं न रात्रिः, तादृशकालार्थे अपि उषस् शब्दः प्रयुज्यते। तर्हि उषः सन्ध्यायां, सन्ध्याकाले, बुध्यते प्रकाशते, बुधधातु अत्र प्रकाशार्थे स्वीकृतः वर्तते इति विग्रहे। उषस् इति उपपदे सकारान्तशब्दः भवति। उषः उषसि उषांसि। इगुपधत्वात्, कः इगुपदज्ञा प्रीगिरः कः, अनेन सूत्रेण कप् प्रत्ययः भवति। उषस् बुध का, क कित् अ अवशिष्यते, अतः पुंगलबुधस्य चैति गुणस्य निषेधः क्ङिति चैत्यनेन भवति, अतः बोध इति न भवति। उषस् बुध। हम्म? तत्र उषस् सकारस्य ऋत्वं भवति, ततः हसि च इत्यनेन उत्वं प्राप्तं भवति। तथा चेत् उषो बुधः इति स्यात्, परन्तु वार्तिकम् एकं भवति। अहरादीनां पत्यादिषु वा रेफः, एतेन अत्र रेफविधानं क्रियते। स च व्यवस्थितविभाषया इह नित्यं, वस्तुतः वार्तिकेन तु विकल्पेन क्रियते, वा इति विकल्पः, परन्तु व्यवस्थितविभाषया एषः नित्यं भवति, विकल्पेन न भवति। या विभाषा भवत्तित्यंशे एव प्रवर्तते, अथवा न भवत्तित्यंशे एव प्रवर्तते लक्ष्यानुरोधेन, सा विभाषा व्यवस्थितविभाषा भवति। एतत् महाभाष्ये कौमुद्यादिषु च विस्तरेण पठ्यते। व्यवस्थितविभाषा का भवति, चत्वारः विभाषायाः ये प्रकाराः सन्ति, प्राप्तविभाषा, अप्राप्तविभाषा, प्राप्ताप्राप्तविभाषा, व्यवस्थितविभाषा च, तेषु एषा अपि एका व्यवस्थितविभाषा भवति, विस्तारार्थं कौमुद्यादिषु अनुसन्धेयम्। ततः अग्रिमं नाम भवति आश्रयाशः इति। तद्विषये कथयति। आश्रयम् आधारम् अश्नाति। तर्हि आश्रय इति कर्मण्युपपदे अशधातुः यः भक्षणार्थकः अशभोजने, तस्मात् धातोः अण् प्रत्ययः भवति। आश्रय अश् अण्,
अतोपधायाः इत्यनेन वृद्धिः भवति। अश धातोः अकारस्य आकारः आश्रय आश अ सवर्णदीर्घः आश्रयाश इति सिद्ध्यति। आङ् उपसर्गपूर्वक शिञ धातोः अच् प्रत्ययेन आश्रयः इति शब्दः सिद्धः भवति। आश्रयाशः पुमान् वह्निः त्रिषु चाश्रयनाशके। आश्रयाश शब्दः पुमान् पुल्लिङ्गे भवति वह्न्यर्थे भवति त्रिषु च आश्रयनाशके। आश्रयनाशकार्थे त्रिषु अपि लिङ्गेषु भवति विशेष्य निघ्नतया इति प्रक्षिप्तश्लोकस्य अभिप्रायः। आश्रयाश इति पाठान्तरमपि दृश्यते। तत्र व्युत्पत्तिभेदः अपि उक्तः अस्ति। आशेः आशेरतेऽत्र इत्याशयः एरच् इति तम् अश्नाति। आशेः आशेरते आशेरते अच्छा अच्छा आंग उपसर्ग पूर्वक शींग शयन इति धातु तस्य बहुवचने भवति। आशेरते शेते शयाते शेरते आंग उपसर्ग योजिते चेत् आशेरते अत्र नाम यस्मिन् आशयनं कुर्वन्ति सः आशयः भवति। एरच् इत्यनेन अच् प्रत्ययः भवति। तम् अश्नाति तम् आशयम् अश्नाति अग्निः इति सः आशयाशः इति पाठभेदः अपि दृश्यते। वस्तुतः अस्माकं पुरतः पाठः तु आश्रयाशः इति दृश्यते। हम्म। आश्रयः अश्नाति नाम बहुविधरीत्या समन्वयनं भवितुमर्हति। तथा अस्माकम् आधारः भवति भोजनम्। आश्रयः अस्माकम् आश्रयः भोजनं। भोजनकारणेन वयं जीवामः। तद् उदरे यदा स्थापयामः अग्निः तद् अश्नाति खादति तदा अस्माकं ग्रोथ वृद्धि जायते इति भावः। अग्रिमः शब्दः प्रायः बृहद्भानुः इति अस्ति। हा, बृहद्भानुः कृशानुः पावको मलः। बृहद्भानुविषये कथयति। बृहन्तः भानवः अस्य इति बहुव्रीहि समासः अस्ति। तत्र अ, बृहत् शब्दः वैशाल्यार्थे भवति। भानुशब्दस्तु भाधातोः नुप्रत्यये सूर्यार्थे भवति। तत्र बृहद्भानु नाम अस्य सूर्याः ये सन्ति ते बृहत् सन्ति। अत्र का विवक्षा स्यात् इति एकवारं कोशान्तरम् अपि पश्यामः। हम्म, अस्ति वा? बृहद्भानु किमर्थं न स्यात्? कोशान्वेषणे पश्यामः। बृहद्भानुः इत्युक्तेन उक्तः उक्ता। अस्तु द्रष्टव्यं तर्हि तु अत्र कः इतिहासः अस्ति नाम अग्नेः बृहन्तः भानवः किमर्थं भवन्ति बृहन्तो बृहन्तः। परन्तु अत्र तु बहुव्रीहिः अस्ति इति स्पष्टं बृहन्तः भानवः अस्य वक्तुमपि शक्यते यतः सूर्ये अपि अग्निः अस्ति खलु। अग्नि कणानाम् एव विशालपिण्डविशेषः सूर्यः। सूर्यः च एकः एव इति नास्ति सूर्यः तु बहवः सन्ति। वेदानुसारं तु बहवः सन्ति।
यथा वयं तु सृष्टेः अत्यन्तं लघुभागे भवामः, पृथ्वी। एतादृश्यः पृथिव्यः अथवा अन्यानि सौरमण्डलानि, अन्याः आकाशगङ्गाः अपि सन्ति। मानवस्य यावत् सामर्थ्यम् आसीत् तावत् सः अन्तरिक्षे अन्वेषणं कृतवान्। सामर्थ्यात् बहिः सः गन्तुं न शक्तः चेत् ततः अग्रे किम् इति प्रश्नः तु सर्वदा भवत्येव। अतः अनन्तं ब्रह्माण्डम्। अस्तु। कृशानुः इति अस्ति खलु अग्रिमः शब्दः। कृशतनूकरणे सम्यक् कृष्यति इति वा? न न, कृशतनूकरणे इति धातु कृष्यति इति प्रयोगः नाम तनूकरणं नाम तत्र तनोति, विस्तारं करोति इति। हम्म, तथा अस्ति। तर्हि अत्र रित्यन् हा, रित्यन्यञ्जी इत्यादि उणादिसूत्रद्वारा आनुक् प्रत्ययः भवति। कृश आनुक्। तत्र आनुक् यः प्रत्ययः भवति सः कित्, एवं खलु। अतः कित्वात् धातोः गुणः न भवति। अन्यथा कर्ष इति स्यात्। तर्हि ऋ तथैव तिष्ठति। कृष् आन् कृशा नैव, आनुक् इत्यस्य आनु अवशिष्यते। कृश आनु कृशानु विभक्तिकार्ये कृते कृशानुः इति सिद्ध्यति। पावकः तदनन्तरम् अनलः। पावकशब्दविषये कथयति। तत्र पुनाति, पूयपवनेति धातोः णुल् दृचौ इत्यनेन किं तत् वृद्धिः अचुन्यनिति इत्यनेन सूत्रेण वृद्धिः भवति। ततः पौ अकः एचोऽयवयवः पावकः। सम्यक्। पावकोऽसौ अग्नौ सदाचारे वह्निमन्थे च चित्रके भल्लातके विडङ्गे च शोधयित्रे नरेऽपि च। एवम् अन्येऽपि अर्थाः अस्य प्रक्षिप्तश्लोकेन उक्ताः सन्ति पावकशब्दस्य। अनलः अनिति अनेन, अनिति अनप्राणने इति धातुः अस्ति। हम्म, प्राणं धारयति। प्राणधारणे अग्निः अपि हेतुः भवति। शरीरस्य निर्माणे तेजः अपि कारणीभूतः भवति। कारणीभूतं भवति तेजः नाम अग्निः। तत्र अन्नधातोः पुषादितादिलितः नैव, पुषादित्वात् उणादिसूत्रेण करच् प्रत्ययः भवति। पुषादयः केचन धातवः तत्र पठिताः, तेभ्यः कलच् प्रत्ययः उक्तः अस्ति। कलचः अल अवशिष्यते चकारस्य इति संज्ञा, ककारस्यापि इति संज्ञा लशक्व तद्धिते इत्यनेन अल अवशिष्यते। अल अनल विभक्तिकार्ये कृते अनलः इति सिद्ध्यति। अनलो वसुभेदे अग्नौ, वसुभेदविशेषे अपि अस्ति, अग्न्यर्थे अपि अस्ति। अनलो निले अनिलार्थे अपि भवति। अनिलं नाम, अनिलः नाम वायुः। वसुभेदे वसौ वर्णौ, वसु वसुदेवे, अच्छा वसुदेवे, हाँ, वसुदेवार्थे अपि अस्ति एतत्। वसौ पृथिव्यर्थे अपि अस्ति, वह्नौ अग्न्यर्थे तु अस्ति एव अनलशब्दः। अपि बहुषु अर्थेषु भवति इति प्रक्षिप्तश्लोकैः उक्तम् अस्ति। आम्, तर्हि अद्यतनश्लोकः सम्पन्नः। अद्यतनपाठं पुरस्कृत्य भवतां कोऽपि प्रश्नः अस्ति चेत् उच्यताम्। आचार्य,
रामचरितमानसे तुलसीदास कविना रचिते, तत्र कृशानुभानुहिमकर इति पदसमूहं पठ्यते। कृशानुभानुहिमकर, तत्र अग्निः, सूर्यः, चन्द्रः। चन्द्रः इति। आम्। तत्र भानुः नाम सूर्यः। सूर्य। अत्र बृहद्भानुः तर्हि कथम् अग्निः सूर्यः इत्येव वा इति। न न, बहुव्रीहि अस्ति, पश्यतु। बृहन्तः भानवः यस्य, आ, नाम बृहद् बृहद् बृहदाकारकाः सूर्याः सन्ति अस्य अग्नेः, अतः एषः बृहद्भानुः भवति। तात्पर्यमिदं यत् सूर्याः ये सन्ति तेषु, सूर्याः नाम हा, सूर्याः नाम यः सूर्यः प्रतिदिनं प्रकाशते, तादृशः तु अन्ये च सूर्याः। आ, न, सूर्य अपि अग्निः अस्ति खलु। आम् अग्नि, सत्यम्। अग्निपिण्डविशेषः सूर्यः, अत एव सर्वं दहति। आम्। ओजोन् लेयर् उल्लङ्घ्य यदि तत्र गच्छामः अस्माकं आ, विनाशः एव भवति। तथा तत्र गेस् सन्ति, नाम अग्निः, अग्निः अपि एकप्रकारेण गेस् एव अस्ति, परन्तु ते बृहन्तः ये सूर्याः सन्ति ते अस्य सन्ति, अतः बहुव्रीहि अस्ति। बृहन्तः भानवः अस्य, नाम अस्य कस्य, अग्नेः, सम्बन्धार्थे बहुव्रीहिः। सम्बन्धी कः, अग्नि, अग्निः। हम्म? तर्हि बृहन्तः भानवः अस्य, नाम अस्य अग्नेः तु बृहद् बृहत् सूर्याः अपि सन्ति इति, तादृशः एषः बृहद्भानुः अस्ति इति भावः अवगतम् आचार्य। एव। जी, तर्हि अन्यः कोऽपि प्रश्नः? महोदय। महोदय, आम्, रजनीशजी। अ, व्रहि इति वृद्धिं प्राप्नोति महोदय, तस्य को अर्थः? पुनश्च कृष्यति विस्तारं करोति, तस्य को अर्थः महोदय? बृहि बृहि वृद्धौ। आम्, नाम यदा एकत्र अग्नेः आरम्भः भवति खलु, तदा तद् उत्तरोत्तरं वृद्धिं प्राप्नोति, सर्वं ज्वालयति, तूषणीं न तिष्ठति। यथा कुत्रचित् भवने वा तृणादिषु वा वने वा अग्निः यदि लग्नः, तर्हि वृद्धिं प्राप्नोति इति भावः तत्र। अपि च कृष्यति इति वा, हा, कृषत्तनूकरणे, तनूकरणं नाम विस्तारः खलु, एतदेव पृच्छति भवान्? आम् महोदय। हा, तयोः मध्ये को भेदः महोदय? भेदः, एकक्षणम्, वृद्धिं प्राप्नोति पुनश्च विस्तारं करोति। एकक्षणम्, प्रायः विस्तारार्थः अन्येपि अर्थाः भवितुमर्हन्ति, सर्वान् एकवारं, नाम तनूकरणम् इत्यनेन। एकक्षणम्। हम्म, ओ, तत्र तनूकरणं नाम कृषता, कृषता आ, विस्तारः। आश्रयस्य तनूकरणं करोति इति किल। हा, कृष्यति, कृषता इति उच्यमानम् अस्ति। तनूकरणं, तनूकरणं नाम कृषता। तर्हि हा, अत्रापि समन्वयनं भवितुम्, तर्हि विस्तारयति इति अर्थः न, तनूकरणं नाम कृषता इति उच्यमानं वर्तते। तनु विस्तारे सः तु भिन्नः धातुः, सत्यं, सः तु मूलधातुः, अत्र तु तनूकरणं, तनूकरणं नाम एवं रीत्या अत्र अर्थः उच्यमानः अस्ति। हम्म, हम्म। तथा चेत् एषः यदि अर्थः, यः अत्र आङ्ग्ले हिन्द्यां च प्रदत्तः, तथा चेत् यः स्थूल पदार्थः अस्ति तत्र कृशताम् आनयति इति, सूक्ष्मताम् आनयति इति। उदाहरणाय 5 kg परिमितं, 5 किलो मितं काष्ठम् अस्ति, तद् यदि ज्वालयामः तत् 10 वा 15 ग्राम् भस्मरूपेण परिवर्तितं भवति। पूर्वं तस्य
आकारः विशालः आसीत्, भारः अपि आसीत्, परन्तु इदानीं तत्र सूक्ष्मता यानी अर्थात् कृशता अथवा सूक्ष्मता, साक्षात् कृशतार्थः अपि साक्षात् न ग्राह्यः, सूक्ष्मताम् आनयति, लाघवम् आनयति इति तनुकरणस्य कृष्यति इत्यस्य अर्थः अत्र अवगन्तव्यः इति चिन्तयामि। महोदय कस्य लाघवता अस्ति? गतपाठे महोदय वयं पठिता महोदय तन्वा ऊनं कृशं पाति। हम्म, अत्र तनूनुपात्। तत्र कृशं पाति, अत्र कृष्यति। हाँ, भवितुमर्हति प्रसङ्गानुरोधेन। तनूनप तत्र घृतार्थे अपि तनूनप इति शब्दः पठितः खलु, द्विधा व्युत्पत्तिः पठिता आसीत् तत्र तनूनुपात् इति शब्दस्य। खलु अत्र पश्यतु, तनूनपात्, तनूं, तत्र तु तनु शब्दः शरीरार्थे अस्ति, अवगच्छति वा? किन्तु न तत्र महोदय पातयति नाम शरीरस्य, पश्यतु अग्निः कृशं बहुविधः भवति। कृशं न पातयति, कृशं तन्वा ऊनं कृशं पाति। आदौ एतां व्युत्पत्तिं पश्यतु, शरीरं न पातयति नाम तेजः अस्माकम् अन्तः यः वर्तते तत्कारणादेव शरीरं स्थितं वर्तते। तेजः नाम उदराग्निः, जठराग्निः, अग्निः बहुविधः भवति खलु। यदि तेजः अन्तः न स्यात् शरीरं पतति, अतः तनूनुपात अस्ति इति। अन्यत् अग्रे किम्? अग्रे महोदय, अत्र अग्रे अपि अन्यः व्युत्पत्ति दत्ता, तन्वा ऊनं कृशं हाँ, पातु। तन्वा ऊनं कृशं पाति। हाँ, अत्र घृतार्थे अस्ति खलु, पाति नाम रक्षति। अत्र कृशं पाति, पाति किन्तु नाम अत्र रक्षति। महोदय अत्र कृशानु इत्य अर्थे कृष्यति इति। हाँ, एवं वा? भवितुमर्हति प्रसङ्गभेदेन विवक्षाभेदः उत्पद्यते खलु। अस्तु। अपि च भोः अत्र पश्यतु, तनूम् ऊनं कृशं पाति इति अग्नेः व्युत्पत्तिः नास्ति। एषा व्युत्पत्तिः तनूनप इति शब्दस्य अस्ति। तनूनपं नाम किं? घृतं। तत्तु शरीरं रक्षति एव खलु घृतं, यदि आयुर्वै घृतम् इति उच्यते आयुर्वेदे। हम्म? तत् अति, तनूनप को जो खाता है वो अग्नि है। तन्वा ऊनं कृशं पाति अग्निः नास्ति, अवगच्छति वा? अवगतं महोदय। हाँ। धूमो धूमो वर्तमा, अस्य धूमो वर्तमा इत्युक्ते महोदय को अर्थः? उक्तं खलु विस्तरेण तदा, श्रुतवान् भवान्? श्रुतवान्, धूमः, किन्तु मया अवगतं न महोदय। हाँ, धूमः अर्थात वर्त्मा। वर्त्मा का अर्थः मार्गः। इदानीं द्विधा भवितुमर्हति। यदा कुत्रापि अग्निं ज्वालयामः तदा साक्षात् अग्निः एव उत्पद्यते इति नास्ति, ततः पूर्वं धूमः किञ्चित् उत्पद्यते, पश्चात् अग्निः उत्पद्यते। अतः आकाशे यत्र यत्र धूमः गच्छति अग्निः अपि तत्र तत्र गच्छति। अग्नेः अ, दिशा अथवा अग्नेः गमनमपि तत्र तत्र एव भवति। एवमपि वक्तुं शक्यते यत् धूमः यत्र यत्र गच्छति अग्निः अपि तत्र तत्र गच्छति। कदाचित् एक्स्पेरिमेण्ट् कृत्वा पश्यतु, कर्गदं ज्वालयतु, आदौ धूमः उत्तिष्ठति, किञ्चित् वा उत्तिष्ठेत्, पश्चात् अग्निः यस्मिन् दिशि धूमः गच्छति तत्रैव अग्नेः शिखा अपि गच्छति इति एवं समन्वयः। अथवा क्वचित् धूमः यदि दृश्यमानः अस्ति आकाशे पर्वते वा, तर्हि वयं तं धूमम् अनुसरन्तः अग्निं प्रति गन्तुं शक्नुमः। नाम धूमः एकप्रकारेण मार्गः अस्ति तस्य अग्नेः अस्तु। इति विवक्षा अस्ति। उष प्रभाते संध्यायाम् इति विश्व, विश्व इति को अर्थः? विश्वकोशः एकः, कोशग्रन्थः अस्तु एकः अस्ति, अस्तु। तस्मिन् एवं लिखितम् अस्ति।
अस्तु। अग्रे पावक इति बहवः महोदय तत्र पदानि सन्ति। सदाचारे वह्निमते चित्रके इत्युक्ते अपि महोदय पर्यायः अस्ति। हाँ, चित्रकशब्दः अपि पर्यायः अस्ति। अग्रे अपि भलातके विञ्चे च भल्लातकः, एते विडङ्गः। एते सर्वे हाँ, एते सर्वे पर्यायाः। हाँ, पर्यायशब्दाः एतेपि सन्ति पावकशब्दस्य। शोधयितृनरः, शोध शोध शोधस्य कर्ता भवति यः नरः, सः अपि अस्य अर्थः अस्ति। अस्तु प्रक्षिप्तशोलोकेन धन्यवादः। एते अर्थाः हाँ, उक्ताः। धन्यवादः धन्यवादः। हाँ, धन्यवादः। सम्यक्। समूहस्थ प्रश्नानाम् उत्तरं तत्रैव दास्यामि। अत्र इतोपि प्रश्नाः भवतां सन्ति चेत् कृपया वक्तुं प्रभवन्ति। अस्तु, तर्हि मङ्गलाचरणं कुर्मः यदि आ- वदन्तु। आचार्य एकः एव प्रश्नः तत्र उषः सन्ध्यायां प्रकाशते इत्यस्य किं तात्पर्यम् इति। हम्म, उषर्बुधः कुत्र आसीत्? किञ्चित् अधः महोदय, किञ्चित् अधः। आश्रयासः हा, इत्यस्मात् अत्रैव पूर्वं। अत्रैव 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 अत्रैव। उषः सन्ध्यायां नाम उषस् शब्दः यः अस्ति सः सन्ध्यार्थे प्रयुज्यते आम्। इति तत्र कोशप्रमाणं दत्तं उषः प्रभाते सन्ध्यायाम्। अतः सन्ध्यार्थे प्रयुक्तः यः उषस् शब्दः तत्र प्रकाशते, तत्र यः दृश्यते, यस्य प्रकाशः अधिकः भवति इति भावः। उषस् शब्दः तु नपुंसकलिङ्गे, अत्र प्रथमा पुरुषस्य प्रथमा विभक्तेः एकवचने प्रयुक्तम् अस्ति उषः। वस्तुतः अधिकं युक्तं तु तदा भवति स्म यदि अत्रापि सप्तमी प्रयोगः एव स्यात्। कथम्? उषसि, तदनन्तरं उषसि बुद्धि, इति। अर्थात् आम्। सन्ध्यायां बुध्यते, प्रकाशते इति चिन्तयामि अहं। तथापि कथञ्चित् समन्वयनं करणीयं चेत् तर्हि आचार्य अत्र सूर्यस्य विषये उच्यते वा? न न, अग्निः किमस्ति, दिवाकालः यः अस्ति खलु मध्याह्ने 12 वादने, तत्र अग्निं ज्वालयामः आम्। चेत् तस्य तथा प्रकाशः न भवति। सन्धिकाले अथवा रात्रौ वा हम्म, तस्य प्रकाशः इति। भवति। अपि च विशेषेण अत्र सन्धिकालः एव कुतः गृहीतः? यथा अग्निहोत्रिणः अग्निहोत्रक्रियां सन्धिकाले कुर्वन्ति, यदा हम्म। रात्रिः न भवति, दिवा अपि न भवति, रात्रिदिवसयोः मेलनं भवति। अतः तादृशसन्ध्याकाले यः प्रकाशते सः अग्निः भवति, उषर्बुधः भवति इति भावः। अस्तु आचार्य। कथम्? अस्तु। महोदय शुष्म इति हम्म। अ, अत्र अत्र महोदय अत्र वदतु। न न एकनिमेषः महोदय। उपरि महोदय किञ्चित् उपरि। हा, अत्र महोदय अ, यत्र आरम्भः अस्ति महोदय शुक्रो वैश्वनारो बहिर् इति शब्दवर्णात् बहिः सुषमा इति व्यस्तं समस्तं नाम इति कश्चित् तत्र समस्तपक्षे एवं अ, अस्य को अर्थः महोदय? शुष्को वैश्वानरो वह्निर्बर्हिः शुष्मा तनूनपात् इति शब्दार्णवात् बर्हिः शुष्मा इति व्यस्तं समस्तं नाम कश्चित्। नाम बर्हिः शुष्मा इति पृथक् पृथक् नाम अस्ति। समासपदं यद् न भवति तद् व्यस्तपदम् इत्युच्यते।
समस्तं नाम कश्चित्, नाम अत्र समासेनापि कश्चन किमपि नाम श्रूयते। बर्हिषुष्मा इति एकमेव नामपि श्रूयते। बर्हिः इति पृथक् अपि श्रूयते, सुष्मा इति पृथक् अपि अस्ति। बर्हिषुष्मा इत्यपि एकमेव नाम अपि श्रूयते। तत्र समस्तपक्षे बर्हिः नाम यदि एतद् एकमेव समस्तपदं स्वीकृतं किं बर्हिषुष्मा इति, तस्मिन् पक्षे व्युत्पत्तिः एवम् अवगन्तव्या। कथं? बर्हिः कुशः, बर्हि अर्थात कुशः, कुशा होती है ना, बर्हिः शुष्म अर्थात बलम अस्य, एवं विग्रह स्वीकरणीय। बर्हि शान्तः, सकारान्तः अपि एषः शब्दः अस्ति, बर्हि पुंसि हुताशने। यदा तु पृथक् पृथक् स्वीकुर्मः, व्यस्तं स्वीकुर्मः, व्यस्तं नाम असमस्तम्, असमासः, तदा तु व्युत्पत्तिः उक्ता एव, बर्हि इत्यस्यापि सुष्मा इत्यस्यापि। यदा समस्तपदम् एकमेव पदं स्वीकुर्मः तदा व्युत्पत्तिः एवं करणीया, तावदेव इति अभिप्रायः। अस्तु, अन्ते न स्त्री कुशे हम्म। अन्तिमः पङ्क्ति महोदय, बर्हि पुंसि हुताशने इत्युक्ते हुताशने इत्यस्य अर्थे बर्हि पुंसि न स्त्री कुशे इत्युक्ते महोदय न स्त्री नपुंसक पुंसि। हाँ, बर्हि शांत, बर्हि पुंसि हुताशनार्थे पुल्लिंगे, न स्त्री कुशे, हाँ कुशार्थे स्त्रीलिंगे न भवति, पुल्लिंगे नपुंसकलिंगे च भवति इति भावः। अवगतं वा? अवगतं महोदय। एक अन्य प्रश्न अपि प्रसंगवशात् मनसि आगच्छति महोदय। अस्, इस्, उस् हम्म। सकारान्त एते शब्दाः एते प्रायः पुल्लिङ्गे नपुंसि भवन्ति। हाँ, कश्चन नियमः अस्ति। हाँ, लिंगानुशासने सन्ति नियमाः सन्ति। केचन प्रत्ययाः सन्ति, इस् तत्र सकारः इतसंज्ञकः न भवति, सः प्रत्ययांशः एव भवति, क्वचित् तस्य इतसंज्ञा भवति। तत्सर्वं लिङ्गानुशासनादिषु द्रष्टव्यम्। अस्तु, यतोहि अप्सरस् इति तत्र मया समूहे अपि स्थापिता, भवान् अपि उत्तरं हम्म। दत्तं। अस् इति प्रायः नपुंसि नो चेत् पुंसि, किन्तु अप्सरस् इति विषय अस् इति स्त्रीलिङ्गे वर्तते। सर्वत्र नास्ति, अपवादाः सन्ति, तदर्थं क्रमेण शास्त्रमध्येतव्यम्। अस्तु, अन्तिमं प्रश्नः अस्ति महोदय। अत्र यः उषर्बुद् अस्ति, हम्म। अत्र प्रत्ययं योजित्वा हम्म। अत्र उपपत् समासः अस्ति। विग्रहं वदतु। अ, प्रभातकाले सन्ध्यार्थे उषः अपि बुध्यते, आम्, हाँ, उपपदसमासः, उपपदसमासः। उपपत् समासः। अवगतम्, अवगतं महोदय, धन्यवादः। यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणा, सेव्यतामक्षयो धीरा सर्श्रिये चामृताय च। एवञ्च प्रथमकाण्डस्य स्वर्गवर्गस्य त्रिपञ्चाशः एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः, भवद्भ्यः श्रोतृभ्यः मान्यः, शुभदिनं। नमः। नमस्ते, धन्यवादाः। धन्यवादः महोदय।